अथैकोनाशीतितमः सर्गः। ततः प्रभातसमये दिवसेऽथ चतुर्दशे समेत्य राजकर्तारो भरतम् वाक्यमब्रुवन्। गतो दशरथः स्वर्गम् यो नो गुरुतरो गुरुः। रामम् प्रव्राज्य वैज्येष्ठम् लक्ष्मणम् च महाबलम्। त्वमद्य भवनो राजा राजपुत्रमहायशः। सङ्गत्या नापराध्नोति राज्यमेतदनायकम्। आभिषेचनिकम् सर्वमिदमादाय राघव। प्रतीक्षते त्वाम् स्वजनश्रेणयश्च नृपात्मजा। राज्यम् गृहाण भरत पितृपैतामहम् ध्रुवम्। अभिषेचय चात्मानम् पाहि चास्मान्नरर्षभा। आभिषेचनिकम् भाण्डम् कृत्वा सर्वम् प्रदक्षिणम्। भरतस्तम् जनम् सर्वम् प्रत्युवाच धृतव्रतः। ज्येष्ठस्य राजता नित्यमुचिता हि कुलस्य नः। नैवम् भवन्तो माम् वक्तुमर्हन्ति कुशला जनाः। रामः पूर्वो हि नो भ्राता भविष्यति महीपतिः। अहम् त्वरण्ये वत्स्यामि वर्षाणि नवपञ्च च। युज्यताम् महती सेना चतुरङ्गमहाबला। आनयिष्याम्यहम् ज्येष्ठम् भ्रातरम् राघवम् वनात्। आभिषेचनिकम् चैव सर्वमेतदुपस्कृतम्। पुरस्कृत्य गमिष्यामि रामहेतोर्वनम् प्रति। तत्रैव तम् नरव्याघ्रमभिषिच्य पुरस्कृतम्। आनयिष्यामि वै रामम् हव्यवाहमिवाध्वरात्। न स कामाम् करिष्यामि स्वामि माम् मातृगन्धिनीम्। वने वत्स्याम्यहम् दुर्गे रामो राजा भविष्यति। क्रियताम् शिल्पिभिः पन्थाः समानि विषमाणि च। दक्षिणश्चानुसंयान्तु पथि दुर्गविचारकाः। एवम् सम्भाषमाणन्तम् रामहेतो नृपात्मजम्। प्रत्युवाच जनः सर्वः श्रीमद्वाक्यमनुत्तमम्। एवम् ते भाषमाणस्य पद्मा श्रीरुपतिष्ठताम्। यस्त्वम् ज्येष्ठे नृपसुते पृथिवीम् दातुमिच्छसि। अनुत्तमम् तद्वचनम् नृपात्मजः प्रभाषितम् संश्रवणे निशम्य च। प्रहर्षजास्तम् प्रति बाष्पबिन्दवो निपेतुरार्यानननेत्रसम्भवाः। ऊचुस्ते वचनमिदम् निशम्य हृष्टाः सामात्याः सपरिषदो वियातशोकाः। पन्थानम् नरवरभक्तिमान् जनश्च व्यादिष्टस्तव वचनाच्च शिल्पिवर्गः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 89तमः सर्गः।